हनुमान् श्रीपदो वायुपुत्रो रुद्रो नघोचरः अमृत्युर्वीरवीरस्य ग्रामवासो जनाश्रयः वनदो निर्गुणः शूरो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाङ्मी सीताशोकविनाशकः पिबः सर्वः वरो व्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिगर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणः प्रकृतिस्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारश्च विश्ववः विश्वात्मा विश्वसेव्यो विश्वो विश्वहरो रविः विश्वज्येष्ठ विश्वगम्यो विश्वध्येयः कलाधरः लवङ्गमः कपिश्रेष्ठो ज्येष्ठो विद्यवनेजरः बालो वृद्धो युवा तत्त्वम् तत्त्वगम्यः